जगदं कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्तिमुक्तिप्रदायकः वाराणसीपुरस्न्यायी कोल्हापुरजपादरः माहुरीपुरभिक्षाक्षी सय्यक्षायी दिगम्बरः इन्द्रनीलसमाकारश्चन्द्रकान्तसमद्युतिः वैदूर्यसदृशस्फूर्तिश्च लिङ्किञ्चित् जटाधरः स्निग्धधावल्ययुक्तक्षो अत्यन्तनीलकनीनकः भ्रूवक्षः श्मश्रुनीलाङ्कः शशाङ्कसदृशाननः हासनिर्जितनिहारः कण्ठनिर्जितकम्बुकः मासलासो दीर्घबाहुः पाणिनिर्जितपल्लवः विशालपीनवक्षाश्च ताम्रपाणिर्दलोदरः प्रथुलश्रोणिललितो विशालजघनस्थः रम्भास्तम्भोपमानो रूर्जानुर्पूर्वैकजङ्गकः गुणगुल्फः कूर्मपृष्ठो लसत्पादोपरिस्थलः रक्तारविन्दसदृश्य रमणीय पदाधर चर्माम्बरधरो योगी स्मृतगामी शणे शणे ज्ञानोपदेशनिरतो विप्रधरण दीक्षितः सिद्धासन समासीन ऋजोकायो हसन्मुख वामहस्तेन वरदो दक्षिणेन भयाकरः बालोन्मत्तपिशाचिभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगाः सर्वकामदा भस्मोद्धूलित सर्वांगो महापातकनाशनः भुक्तिप्रदो मुक्तिदाता जीवन मुक्तो न संशयः एवं ध्यात्वा अनन्यचितो मदवज्रकवचं पठेत् मामेव पश्यन् सर्वत्र स मया सह सञ्चरेत् दिगम्बरं भस्म सुगन्धलेपनं चक्रं त्रिशूलं डमरूं गदायुधं पद्मासनं योगी मुनीन्द्रवन्दितं दत्तेति नाम स्मरणेन नित्यम् ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पातवान् सूययश्चन्द्रमण्डलमध्यगः कूर्चं मनोमयः पातु हंक्षं द्विदलपद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशारब्जस्थतः स्वात्मा अवताङ्गलं स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृताधिभुः जत्रुणी शत्रुजितः पातु पातु वक्षः स्थलं हरिः काठिदान्त द्वादशार पद्मगौ मारुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोग्यः कुक्षी पातु कृपानिधिः डकारादि फकारान्त दशारस सीरुहे नाभिस्थले वर्तमानो नाभिं वहनात्मको वतुः वह्नि तत्त्वमयो योगी रक्षतान् मणिपूरकं कंठीं कटिस्थ ब्रह्माण्ड वासुदेवात्मको वतु बकारादि कलारान्त षट्पत्राम्बुज बोधकः जलतत्त्वमयो योगी स्वधिष्ठानममावतु सिद्धासन समासीन उरु सिद्धेश्वरो आवतु वादी शांत चतुष्पत्रसरो रोहणी बोधकः मूलाधारं महीरूपो रक्षता दीर्घ निग्रही पृष्ठं च सर्वत्र पातु जानुनस्यत कराम्बुजः जंगे पात्वव भूतेन्द्रः पात्वमंघ्रि तीर्थ पाव
पावनः सर्वांग पातु सर्वात्मा रोमाण्यवतु केशवः चर्म चर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मासं मासकरः पातु मज्जां मज्जात्मकोऽवतु अस्थिनरिस्थिदिः पायान् मेधान् वेदः प्रपालयेत् शुक्रं सुखकरः पातु चितं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं ऋषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पातवीशः पातु ज्ञानेन्द्रियाणज्यः बन्धून् बन्धुतमः पायाश्च शत्रुभयः पातु शत्रुजित ग्रहारामधनक्षेत्र पुत्रादीनं शङ्करोऽवतु भार्यां प्रकृतिवितः पातु पश्वाणीन्द पातु शङ्करभृत प्राणान् पातु प्रधानाज्ञो भिक्षया दीन पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरी मम प्राच्यां विषहरः पातु पातवाग्नेययां मखात्मकः याम्यां धर्मात्मकः पातु नैऋत्यां सर्ववैहृता वराहः पातु वरुण्यां वायव्यायां प्राणदो अवतु कौबेर्यान् धनदः पातु पातवैश्यानां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ता जटाधरा रक्षहीनमतु यत्यस्थानमं रक्षात्वादिमुनीश्वरः एतन्मे वज्रकवचं यः पठेश्च शृणुयादपि वज्रकायश्चरिञ्जीवी दत्तात्रेयोऽहं ब्रुवम् त्यागी भोगी महायोगी सुख दुःख विवर्जितः सर्वत्र सिद्ध संकल्पो जीवन्मुक्तो वर्तते इक्तयुक्तवान्तर्धदे योगी दत्तात्रेयो दिगंबरा दलादनोऽपि तज्जाप्त्वा जीवन्मुक्तः स वर्तते भिल्लो दूरश्रवानां तदानीं श्रुतवादिनं साकृच्च श्रवणमात्रेण वज्रांगो भवदप्यासो जगदं कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्ति मुक्ति प्रदायकः वाराणसी पुरस्न्यायी कोलापुरजपादरः माहुरीपुर भिक्षाक्षी सय्यक्षायी दिगंबरा इंद्रनील समाकारश्चंद्रकांत समद्युतिः वैदूर्य सदृश स्फूर्तिश्च लिंक किंचित जटाधरः स्निग्ध धावल्ययुक्तक्षो अत्यंत नीलकनीनकः भ्रुवक्षः श्मश्रु नीलांकः शशांक सदृशाननः हास निर्जित निहारः कंठ निर्जित कंबुकः मासलासो दीर्घबाहुः पाणि निर्जित पल्लवः विशाल पीन वक्षाश्च ताम्रपाणिर्दलोदरः प्रथुल श्रोणी ललितो विशालज घनस्थः रंभास्तंभोपमानो रूर्जानुर्पूर्वैक जंगकः गुणगुल्फः कूर्मपृष्ठो लसत्पादोपरिस्थलः रक्तारविंद सदृश्य रमणीय पदाधर चर्मांबरधरो योगी स्मृतगामी शणे शणे ज्ञानोपदेशनरतो विप्रधरण दीक्षितः सिद्धासन समासीन ऋजोकायो हसन्मुख वामहस्तेन वरदो दक्षिणेन भयाकरः बालोन्मत्त पिशाचिभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानंदो निरंजनः सर्वरूपी सर्वदाता सर्वगाः सर्वकामदा भस्मो धूलित सर्वांगो महापातक नाशनः भुक्ति प्रदो मुक्तिदाता जीवन मुक्तो न संशयः एवं ध्यात्वा अनन्यचितो मद वज्र कवचं पठेत् मां
मामेव पश्यन् सर्वत्र स मया सह सञ्चरेत्। दिगम्बरं भस्म सुगन्धलेपनं चक्रं त्रिशूलं डमरूं गदायुधं पद्मासनं योगी मुनीन्द्रवन्दितं दत्तेति नाम स्मरणेन नित्यम्। ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पातवान् सूययश्चन्द्रमण्डलमध्यगः कूर्चं मनोमयः पातु हंक्षं द्विदलपद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशारब्जस्थतः स्वात्मा अवताङ्गलं स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृताधिभुः जत्रुणी शत्रुजितः पातु पातु वक्षः स्थलं हरिः काठिदान्त द्वादशार पद्मगौ मारुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोग्यः कुक्षी पातु कृपानिधिः डकारादि फकारान्त दशारस सीरुहे नाभिस्थले वर्तमानो नाभिं वहनात्मको वतुः वह्नि तत्त्वमयो योगी रक्षतान् मणिपूरकं कंठीं कटिस्थ ब्रह्माण्ड वासुदेवात्मको वतु बकारादि कलारान्त षट्पत्राम्बुज बोधकः जलतत्त्वमयो योगी स्वधिष्ठानममावतु सिद्धास समासीन उरु सिद्धेश्वरो आवतु वादी शांत चतुष्पत्रसरो रोहणी बोधकः मूलाधारं महीरूपो रक्षता दीर्घ निग्रही पृष्ठं च सर्वत्र पातु जानुनस्यत कराम्बुजः जंगे पात्ववधूतेन्द्रः पात्वमङ्घ्रि तीर्थ पावनः सर्वांग पातु सर्वात्मा रोमाण्यवतु केशवः चर्म चर्माम्बरः पातु रतं भक्ति प्रियोवतु मासं मासकरः पातु मज्जां मज्जात्मकोवतु अस्थि नरिस्थिदिः पायान मेधान् वेधः प्रपालयेत् शुक्रं सुखकरः पातु चितं पातु दृढा प्रतिः मनोबुद्धिमहङ्कारं हृषिकेशात्मकोवतु कर्मेन्द्रियाणि पातवीशः पातु ज्ञानेन्द्रियाणजः बन्धून् बन्धुतमः पायाश्च शत्रुभयः पातु शत्रुजित ग्रहाराम धनक्षेत्र पुत्रादीनं शङ्करोवतु भार्यां प्रकृतिवितः पातु पश्वाणीन्द पातु शङ्करभृत प्राणान् पातु प्रधानाज्ञो भिक्षयादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरी मम प्राच्यां विषहरः पातु पातवाग्नेययां मखात्मकः याम्यां धर्मात्मकः पातु नैऋत्यां सर्ववैहृता वराहः पातु वरुण्यां वायव्यायां प्राणदो अवतु कौबेर्यान् धनदः पातु पातवैश्यानां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ता जटाधरा रक्षहीनमतु यत्यस्थानमं रक्षात्वादिमुनीश्वरः एतन्मे वज्रकवचं यः पठेश्च शृणुयादपि वज्रकायश्चिरञ्जीवी दत्तात्रेयोऽहं ब्रुवम् त्यागी भोगी महायोगी सुख दुःख विवर्जितः सर्वत्र सिद्ध संकल्पो जीवन्मुक्तो वर्तते इक्तयुक्तवान्तर्धदे योगी दत्तात्रेयो दिगंबरा दलादनोऽपि तज्जाप्त्वा जीवन्मुक्तः स वर्तते भिल्लो दूरश्रवाणां तदानीं श्रुतवादिनं साकृच्य श्रवणमात्रेण वज्रांगो भवदप्यासो जगदं कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्ति मुक्ति प्रदायकः
वाराणसीपुरस्न्यायी कोल्हापुरजपादरः माहुरीपुरभिक्षाक्षी सय्यक्षायी दिगम्बरः इन्द्रनीलसमाकारश्चन्द्रकान्तसमद्युतिः वैदूर्यसदृशस्फूर्तिश्च लिङ्किञ्चित् जटाधरः स्निग्धधावल्ययुक्तक्षो अत्यन्तनीलकनीनकः भ्रूवक्षः श्मश्रुनीलाङ्कः शशाङ्कसदृशाननः हासनिर्जितनिहारः कण्ठनिर्जितकम्बुकः मासलासो दीर्घबाहुः पाणिनिर्जितपल्लवः विशालपीनवक्षाश्च ताम्रपाणिर्दलोदरः प्रथुलश्रोणीललितो विशालजघनस्थः रम्भास्तम्भोपमानो रूर्जानूर्पूर्वैकजङ्गकः गुणगुल्फः कूर्मपृष्ठो लसत्पादोपरिस्थलः रक्तारविन्दसदृश रमणीय पदाधर चर्माम्बरधरो योगी स्मृतगामी शणे शणे ज्ञानोपदेशनिरतो विप्रधरण दीक्षितः सिद्धासन समासीन ऋजोकायो हसन्मुख वामहस्तेन वरदो दक्षिणेन भयाकरः बालोन्मत्तपिशाचिभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगाः सर्वकामदा भस्मोद्धूलित सर्वांगो महापातकनाशनः भुक्तिप्रदो मुक्तिदाता जीवन मुक्तो न संशयः एवं ध्यात्वा अनन्यचितो मदवज्रकवचं पठेत् मामेव पश्यन् सर्वत्र स मया सह सञ्चरेत् दिगम्बरं भस्म सुगन्धलेपनं चक्रं त्रिशूलं डमरूं गदायुधं पद्मासनं योगी मुनीन्द्रवन्दितं दत्तेति नाम स्मरणेन नित्यम् ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पातवान् सूययश्चन्द्रमण्डल मध्यगः कूर्चं मनोमयः पातु हंक्षं द्विदल पद्मभुः ज्योतिरूपो क्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशारब्जस्थतः स्वात्मा अवताङ्गलं स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृताधिभुः जत्रुणी शत्रुजितः पातु पातु वक्षः स्थलं हरिः काठिदान्त द्वादशार पद्मगौ मारुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोग्यः कुक्षी पातु कृपानिधिः डकारादि फकारान्त दशारस सीरुहे नाभिस्थले वर्तमानो नाभिं वहनात्मको वतुः वह्नि तत्त्वमयो योगी रक्षतान् मणिपूरकं कंठीं कटिस्थ ब्रह्माण्ड वासुदेवात्मको वतु बकारादि कलारान्त षट्पत्राम्बुज बोधकः जलतत्त्वमयो योगी स्वधिष्ठानममावतु सिद्धासन समासीन उरु सिद्धेश्वरो आवतु वादी शांत चतुष्पत्रसरो रोहणी बोधकः मूलाधारं महीरूपो रक्षता दीर्घ निग्रही पृष्ठं च सर्वत्र पातु जानुनस्यत कराम्बुजः जंगे पात्ववधूतेन्द्रः पात्वमङ्घ्रि तीर्थ पावनः सर्वांग पातु सर्वात्मा रोमाण्यवतु केशवः चर्म चर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मासं मासकरः पातु मज्जां मज्जात्मकोऽवतु अस्थिनरिस्थिदिः पायान्मेधान् वेदः प्रपालयेत् शुक्रं सुखकरः पातु चितं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं ऋषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पातवीशः पातु ज्ञानेन्द्रियाणज्यः बन्धून् बन्धुतमः पायाश्च शत्रुभय
क्षयः पातु शत्रुजित ग्रहाराम धनक्षेत्र पुत्रादीनं शङ्करोऽवतु भार्यां प्रकृतिवितः पातु पश्वाणीन्द पातु शङ्करभृत प्राणान् पातु प्रधानाज्ञो भिक्षया दीन पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरी मम प्राच्यां विषहरः पातु पातवाग्नेययां मखात्मकः याम्यां धर्मात्मकः पातु नैऋत्यां सर्ववैहृता वराहः पातु वरुण्यां वायव्यायां प्राणदो अवतु कौबेर्यान् धनदः पातु पातवैश्यानां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ता जटाधरा रक्षहीनमतु यत्यस्थानमं रक्षात्वादिमुनीश्वरः एतन्मे वज्रकवचं यः पठेश्च शृणुयादपि वज्रकायश्चरिञ्जीवी दत्तात्रेयोऽहं ब्रुवम् त्यागी भोगी महायोगी सुखदुःख विवर्जितः सर्वत्र सिद्ध संकल्पो जीवन्मुक्तो वर्तते इक्तयुक्तवान्तर्धदे योगी दत्तात्रेयो दिगंबरा दलादनोऽपि तज्जाप्त्वा जीवन्मुक्तः स वर्तते भिल्लो दूरश्रवानां तदानीं श्रुतवादिनं साकृच्य श्रवणमात्रेण वज्रांगो भवदप्यासो जगदं कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्ति मुक्ति प्रदायकः वाराणसी पुरस्न्यायी कोलापुरजपादरः माहुरीपुर भिक्षाक्षी सय्यक्षायी दिगंबरा इंद्रनील समाकारश्चंद्रकांत समद्युतिः वैदूर्य सदृश स्फूर्तिश्च लिंक किंचित जटाधरः स्निग्ध धावल्ययुक्तक्षो अत्यंत नीलकनीनकः भ्रुवक्षः श्मश्रु नीलांकः शशांक सदृशाननः हास निर्जित निहारः कंठ निर्जित कंबुकः मासलासो दीर्घबाहुः पाणि निर्जित पल्लवः विशाल पीन वक्षाश्च ताम्रपाणिर्लोदरः प्रथुल श्रोणी ललितो विशालज घनस्थः रंभास्तंभोपमानो रूर्जानूर्पूर्वैक जंगकः गुणगुल्फः कूर्मपृष्ठो लसत्पादोपरिस्थलः रक्तारविंद सदृश्य रमणीय पदाधर चर्मांबरधरो योगी स्मृतगामी शणे शणे ज्ञानोपदेशनरतो विप्रधरण दीक्षितः सिद्धासन समासीन ऋजोकायो हसन्मुख वामहस्तेन वरदो दक्षिणेन भयाकरः बालोन्मत्त पिशाचिभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानंदो निरंजनः सर्वरूपी सर्वदाता सर्वगाः सर्वकामदा भस्मो धूलित सर्वांगो महापातक नाशनः भुक्ति प्रदो मुक्तिदाता जीवन मुक्तो न संशयः एवं ध्यात्वा अनन्यचितो मदवज्र कवचं पठेत् मामेव पश्यन् सर्वत्र समया सह संचरेत् दिगंबरं भस्म सुगंधलेपनं चक्रं त्रिशूलं डमरूं गदायुधं पद्मासनं योगी मुनीन्द्र वंदितं दत्तेति नाम स्मरणेन नित्यम् ओम दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पातवान् सूययश्चन्द्रमण्डल मध्यगः कूर्चं मनोमयः पातु हंक्षं द्विदल पद्मभुः ज्योतिरूपो क्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशारब्ज
विलोक्य स्थितः स्वात्मा अवताङ्गलम् स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृताधिभुः जत्रुणी शत्रुजितः पातु पातु वक्षः स्थलं हरिः काठिदान्त द्वादशार पद्मगौ मारुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोग्यः कुक्षी पातु कृपानिधिः डकारादि फकारान्त दशारस सीरुहे नाभिस्थले वर्तमानो नाभिं वहनात्मको वतुः वह्नि तत्त्वमयो योगी रक्षतान् मणिपूरकं कंठीं कटिस्थ ब्रह्माण्ड वासुदेवात्मको वतु बकारादि कलारान्त षट्पत्राम्बुज बोधकः जलतत्त्वमयो योगी स्वधिष्ठानममावतु सिद्धास समासीन उरु सिद्धेश्वरो आवतु वादी शांत चतुष्पत्रसरो रोहणी बोधकः मूलाधारं महीरूपो रक्षता दीर्घ निग्रही पृष्ठं च सर्वत्र पातु जानुनस्यत कराम्बुजः जंगे पात्ववधूतेन्द्रः पात्वमङ्घ्रि तीर्थ पावनः सर्वांग पातु सर्वात्मा रोमाण्यवतु केशवः चर्म चर्माम्बरः पातु रतं भक्ति प्रियोवतु मासं मासकरः पातु मज्जां मज्जात्मकोवतु अस्थि नरिस्थिदिः पायान मेधान् वेधः प्रपालयेत् शुक्रं सुखकरः पातु चितं पातु दृढा प्रतिः मनोबुद्धिमहङ्कारं हृषिकेशात्मकोवतु कर्मेन्द्रियाणि पातवीशः पातु ज्ञानेन्द्रियाणज्यः बन्धून् बन्धुतमः पायाश्च शत्रुभयः पातु शत्रुजित ग्रहाराम धनक्षेत्र पुत्रादीनं शङ्करोवतु भार्यां प्रकृतिवितः पातु पश्वाणीन्द पातु शङ्करभृत प्राणान् पातु प्रधानाज्ञो भिक्षयादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरी मम प्राच्यां विषहरः पातु पातवाग्नेययां मखात्मकः याम्यां धर्मात्मकः पातु नैऋत्यां सर्ववैहृता वराहः पातु वरुण्यां वायव्यायां प्राणदो अवतु कौबेर्यान् धनदः पातु पातवैश्यानां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ता जटाधरा रक्षहीनमतु यत्यस्थानमं रक्षात्वादिमुनीश्वरः एतन्मे वज्रकवचं यः पठेश्च शृणुयादपि वज्रकायश्चरिञ्जीवी दत्तात्रेयोऽहं ब्रुवम् त्यागी भोगी महायोगी सुख दुःख विवर्जितः सर्वत्र सिद्ध संकल्पो जीवन्मुक्तो वर्तते इक्तयुक्तवान्तर्धदे योगी दत्तात्रेयो दिगंबरा दलादनोऽपि तज्जाप्त्वा जीवन्मुक्तः स वर्तते भिल्लो दूरश्रवाणां तदानीं श्रुतवादिनं साकृच्य श्रवणमात्रेण वज्रांगो भवदप्यासो जगदं कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्ति मुक्ति प्रदायकः वाराणसी पुरस्न्यायी कोल्हापुर जपादरः माहुरीपुर भिक्षाक्षी सय्यक्षायी दिगंबरः इंद्रनील समाकारश्चंद्रकांत समद्युतिः वैदूर्य सदृश स्फूर्तिश्च लिंक किंचित जटाधरः स्निग्ध धावल्ययुक्तक्षो अत्यंत नीलक नीनकः भ्रुवक्षः श्मश्रु नीलांकः शशांक सदृशाननः
हासनिर्जित निहारः कण्ठनिर्जित कम्बुकः मासलासो दीर्घबाहुः पाणिनिर्जित पल्लवः विशालपीनवक्षाश्च ताम्रपाणिर्दलोदरः प्रथुलश्रोणीललितो विशालजघनस्थः रम्भास्तम्भोपमानो रूर्जानुर्पूर्वैकजङ्गकः गुणगुल्फः कूर्मपृष्ठो लसत्पादोपरिस्थलः रक्तारविन्दसदृश्य रमणीयपदाधर चर्माम्बरधरो योगी स्मृतगामी शणे शणे ज्ञानोपदेशनिरतो विप्रधरण दीक्षितः सिद्धासन समासीन ऋजोकायो हसन्मुख वामहस्तेन वरदो दक्षिणेन भयाकरः बालोन्मत्तपिशाचिभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगाः सर्वकामदा भस्मोद्धूलित सर्वांगो महापातकनाशनः भुक्तिप्रदो मुक्तिदाता जीवन मुक्तो न संशयः एवं ध्यात्वा अनन्यचितो मदवज्रकवचं पठेत् मामेव पश्यन् सर्वत्र स मया सह सञ्चरेत् दिगम्बरं भस्म सुगन्धलेपनं चक्रं त्रिशूलं डमरूं गदायुधं पद्मासनं योगी मुनीन्द्रवन्दितं दत्तेति नाम स्मरणेन नित्यम् ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पातवान् सूययश्चन्द्रमण्डल मध्यगः कूर्चं मनोमयः पातु हंक्षं द्विदल पद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशारब्जस्थतः स्वात्मा अवताङ्गलं स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृताधिभुः जत्रुणी शत्रुजितः पातु पातु वक्षः स्थलं हरिः काठिदान्त द्वादशार पद्मगौ मारुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोग्यः कुक्षी पातु कृपानिधिः डकारादि फकारान्त दशारस सीरुहे नाभिस्थले वर्तमानो नाभिं वहनात्मको वतुः वह्नि तत्त्वमयो योगी रक्षतान् मणिपूरकं कंटिं कटिस्थ ब्रह्माण्ड वासुदेवात्मको वतु बकारादि कलारान्त षट्पत्राम्बुज बोधकः जलतत्त्वमयो योगी स्वधिष्ठानममावतु सिद्धासन समासीन उरु सिद्धेश्वरो आवतु वादी शांत चतुष्पत्रसरो रोहणी बोधकः मूलाधारं महीरूपो रक्षता दीर्घ निग्रही पृष्ठं च सर्वत्र पातु जानुनस्यत कराम्बुजः जंगे पात्ववधूतेन्द्रः पात्वमङ्घ्रि तीर्थ पावनः सर्वांग पातु सर्वात्मा रोमाण्यवतु केशवः चर्म चर्माम्बरः पातु रतं भक्ति प्रियोवतु मासं मासकरः पातु मज्जां मज्जात्मकोवतु अस्थिनरिस्थिदिः पायान मेधान् वेदः प्रपालयेत् शुक्रं सुखकरः पातु चितं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं ऋषिकेशात्मकोवतु कर्मेन्द्रियाणि पातवीशः पातु ज्ञानेन्द्रियाणज्यः बन्धून् बन्धुतमः पायाश्च शत्रुभयः पातु शत्रुजित ग्रहारामधनक्षेत्र पुत्रादीनं शङ्करोवतु भार्यां प्रकृतिवितः पातु पश्वाणीन्द पातु शङ्करभृत प्राणान् पातु प्रधानाज्ञो भिक्षया दीन पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखा
पश्चात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरी मम प्राच्यां विषहरः पातु पातवाग्नेययां मखात्मकः याम्यां धर्मात्मकः पातु नैऋत्यां सर्ववैहृता वराहः पातु वरुण्यां वायव्यायां प्राणदो अवतु कौबेर्यान् धनदः पातु पातवैश्यानां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ता जटाधरा रक्षहीनमतु यत्यस्थानमं रक्षात्वादिमुनीश्वरः एतन्मे वज्रकवचं यः पठेश्च शृणुयादपि वज्रकायश्चिरञ्जीवी दत्तात्रेयोऽहं ब्रुवम् त्यागी भोगी महायोगी सुख दुःख विवर्जितः सर्वत्र सिद्ध संकल्पो जीवन्मुक्तो वर्तते इक्तयुक्तवान्तर्धदे योगी दत्तात्रेयो दिगंबरा दलादनोऽपि तज्जाप्त्वा जीवन्मुक्तः स वर्तते भिल्लो दूरश्रवानां तदानीं श्रुतवादिनं साकृच्य श्रवणमात्रेण वज्रांगो भवदप्यासो जगदं कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्ति मुक्ति प्रदायकः वाराणसी पुरस्न्यायी कोलापुरजपादरः माहुरीपुर भिक्षाक्षी सय्यक्षायी दिगंबरा इंद्रनील समाकारश्चंद्रकांत समद्युतिः वैदूर्य सदृश स्फूर्तिश्च लिंक किंचित जटाधरः स्निग्ध धावल्ययुक्तक्षो अत्यंत नीलकनीनकः भ्रुवक्षः श्मश्रु नीलांकः शशांक सदृशाननः हास निर्जित निहारः कंठ निर्जित कंबुकः मासलासो दीर्घबाहुः पाणि निर्जित पल्लवः विशाल पीन वक्षाश्च ताम्रपाणिर्लोदरः प्रथुल श्रोणी ललितो विशालज घनस्थः रंभास्तंभोपमानो रूर्जानुर्पूर्वैक जंगकः गुणगुल्फः कूर्मपृष्ठो लसत्पादोपरिस्थलः रक्तारविंद सदृश्य रमणीय पदाधर चर्मांबरधरो योगी स्मृतगामी शणे शणे ज्ञानोपदेशनिरतो विप्रधरण दीक्षितः सिद्धासन समासीन ऋजोकायो हसन्मुख वामहस्तेन वरदो दक्षिणेन भयाकरः बालोन्मत्त पिशाचिभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगाः सर्वकामदा भस्मोद्धूलित सर्वांगो महापातकनाशनः भुक्तिप्रदो मुक्तिदाता जीवन मुक्तो न संशयः एवं ध्यात्वा अनन्यचितो मदवज्रकवचं पठेत् मामेव पश्यन् सर्वत्र स मया सह सञ्चरेत् दिगम्बरं भस्म सुगन्धलेपनं चक्रं त्रिशूलं डमरूं गदायुधं पद्मासनं योगी मुनीन्द्रवन्दितं दत्तेति नाम स्मरणेन नित्यम् ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पातवान् सूययश्चन्द्रमण्डल मध्यगः कूर्चं मनोमयः पातु हंक्षं द्विदल पद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशारब्जस्ततः स्वात्मा अवतां
मङ्गलम् स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृताधिभुः जत्रुणि शत्रुजितः पातु पातु वक्षः स्थलं हरिः काठिदान्त द्वादशार पद्मगौ मारुतात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोग्यः कुक्षी पातु कृपानिधिः डकारादि फकारान्त दशारस सीरुहे नाभिस्थले वर्तमानो नाभिं वहनात्मको वतुः वह्नि तत्त्वमयो योगी रक्षतान् मणिपूरकं कंठीं कटिस्थ ब्रह्माण्ड वासुदेवात्मको वतु बकारादि कलारान्त षट्पत्राम्बुज बोधकः जलतत्त्वमयो योगी स्वधिष्ठानममावतु सिद्धास समासीन उरु सिद्धेश्वरो आवतु वादी शांत चतुष्पत्रसरो रोहणी बोधकः मूलाधारं महीरूपो रक्षता दीर्घ निग्रही पृष्ठं च सर्वत्र पातु जानुनस्यत कराम्बुजः जंगे पात्ववधूतेन्द्रः पात्वमङ्घ्रि तीर्थ पावनः सर्वांग पातु सर्वात्मा रोमाण्यवतु केशवः चर्म चर्माम्बरः पातु रतं भक्ति प्रियोवतु मासं मासकरः पातु मज्जां मज्जात्मकोवतु अस्थि नरिस्थिदिः पायान मेधान् वेधः प्रपालयेत् शुक्रं सुखकरः पातु चितं पातु दृढा रतिः मनोबुद्धिमहङ्कारं हृषिकेशात्मकोवतु कर्मेन्द्रियाणि पातवीशः पातु ज्ञानेन्द्रियाणज्यः बन्धून् बन्धुतमः पायाश्च शत्रुभयः पातु शत्रुजित ग्रहारामधनक्षेत्र पुत्रादीनं शङ्करोवतु भार्यां प्रकृतिवितः पातु पश्वाणीन्द पातु शङ्करभृत प्राणान् पातु प्रधानाज्ञो भिक्षयादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरी मम प्राच्यां विषहरः पातु पातवाग्नेययां मखात्मकः याम्यां धर्मात्मकः पातु नैऋत्यां सर्ववैहृता वराहः पातु वरुण्यां वायव्यायां प्राणदो अवतु कौबेर्यान् धनदः पातु पातवैश्यानां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ता जटाधरा रक्षहीनमतु यत्यस्थानमं रक्षात्वादिमुनीश्वरः एतन्मे वज्रकवचं यः पठेश्च शृणुयादपि वज्रकायश्चरिञ्जीवी दत्तात्रेयोऽहं ब्रुवम् त्यागी भोगी महायोगी सुख दुःख विवर्जितः सर्वत्र सिद्ध संकल्पो जीवन्मुक्तो वर्तते इक्तयुक्तवान्तर्धदे योगी दत्तात्रेयो दिगंबरा दलादनोऽपि तज्जाप्त्वा जीवन्मुक्तः स वर्तते भिल्लो दूरश्रवाणां तदानीं श्रुतवादिनं साकृच्च श्रवणमात्रेण वज्रांगो भवदप्यासो जगदं कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्ति मुक्ति प्रदायकः वाराणसी पुरस्न्यायी कोल्हापुरजपादरः माहुरीपुर भिक्षाक्षी सय्यक्षायी दिगंबरः इंद्रनील समाकारश्चंद्रकांत समद्युतिः वैदूर्य सदृश स्फूर्तिश्च लिंक किंचित जटाधरः स्निग्ध धावल्ययुक्तक्षो अत्यंत नीलकनीनकः भ्रुवक्षः श्मश्रु नीलांकः शशांक सदृशाननः
हासनिर्जित निहारः कंठ निर्जित कंबुकः मासलासो दीर्घबाहुः पाणिनिर्जित पल्लवः विशाल पीन वक्षाश्च ताम्रपाणिर्दलोदरः प्रथुल श्रोणी ललितो विशालज घनस्थः रंभास्तंभोपमानो रूर्जानुर्पूर्वैक जंगकः गुणगुल्फः कूर्म पृष्ठो लसत्पादोपरिस्थलः रक्तारविंद सदृश्य रमणीय पदाधर चर्मांबरधरो योगी स्मृतगामी शणे शणे ज्ञानोपदेश निरतो विप्रधरण दीक्षितः सिद्धासन समासीन ऋजोकायो हसन्मुख वामहस्तेन वरदो दक्षिणेन भयाकरः बालोन्मत्त पिशाचिभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगाः सर्वकामदा भस्मोद्धूलित सर्वांगो महापातकनाशनः भुक्तिप्रदो मुक्तिदाता जीवन मुक्तो न संशयः एवं ध्यात्वा अनन्यचितो मदवज्रकवचं पठेत् मामेव पश्यन् सर्वत्र स मया सह सञ्चरेत् दिगम्बरं भस्म सुगन्धलेपनं चक्रं त्रिशूलं डमरूं गदायुधं पद्मासनं योगी मुनीन्द्रवन्दितं दत्तेति नाम स्मरणेन नित्यम् ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पातवान् सूययश्चन्द्रमण्डल मध्यगः कूर्चं मनोमयः पातु हंक्षं द्विदल पद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशारब्जस्थतः स्वात्मा अवताङ्गलं स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृताधिभुः जत्रुणी शत्रुजितः पातु पातु वक्षः स्थलं हरिः काठिदान्त द्वादशार पद्मगौ मारुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोग्यः कुक्षी पातु कृपानिधिः डकारादि फकारान्त दशारस सीरुहे नाभिस्थले वर्तमानो नाभिं वहनात्मको वतुः वह्नि तत्त्वमयो योगी रक्षतान् मणिपूरकं कंठीं कटिस्थ ब्रह्माण्ड वासुदेवात्मको वतु बकारादि कलारान्त षट्पत्राम्बुज बोधकः जलतत्त्वमयो योगी स्वधिष्ठानममावतु सिद्धासन समासीन उरु सिद्धेश्वरो आवतु वादी शांत चतुष्पत्रसरो रोहणी बोधकः मूलाधारं महीरूपो रक्षता दीर्घ निग्रही पृष्ठं च सर्वत्र पातु जानुनस्यत कराम्बुजः जंगे पात्ववधूतेन्द्रः पात्वमङ्घ्रि तीर्थ पावनः सर्वांग पातु सर्वात्मा रोमाण्यवतु केशवः चर्म चर्माम्बरः पातु रतं भक्ति प्रियोवतु मासं मासकरः पातु मज्जां मज्जात्मकोवतु अस्थिनरिस्थिदिः पायान मेधान् वेदः प्रपालयेत् शुक्रं सुखकरः पातु चितं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं ऋषिकेशात्मकोवतु कर्मेन्द्रियाणि पातवीशः पातु ज्ञानेन्द्रियाणज्यः बन्धून् बन्धुतमः पायाश्च शत्रुभयः पातु शत्रुजित ग्रहाराम धनक्षेत्र पुत्रादीनं शङ्करोवतु भार्यां प्रकृतिवितः पातु पश्वाणीन्द पातु शङ्कर भृत प्राणान् पातु प्रधानाज्ञो भिक्षयादीन पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरी मम प्राच्यां विषहरः पातु
पातु पातवाग्नेययां मखात्मकः याम्यां धर्मात्मकः पातु नैऋत्यां सर्ववैहृता वराहः पातु वरुण्यां वायव्यायां प्राणदो अवतु कौबेर्यान् धनदः पातु पातवैश्यानां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ता जटाधरा रक्षहीनमतु यत्यस्थानमं रक्षात्वादिमुनीश्वरः एतन्मे वज्रकवचं यः पठेश्च शृणुयादपि वज्रकायश्चिरञ्जीवी दत्तात्रेयोऽहं ब्रुवं त्यागी भोगी महायोगी सुखदुःख विवर्जितः सर्वत्र सिद्धसंकल्पो जीवन्मुक्तो वर्तते इक्तयुक्तवान्तर्धदे योगी दत्तात्रेयो दिगंबरा दलादनोऽपि तज्जाप्त्वा जीवन्मुक्तः स वर्तते भिल्लो दूरश्रवाणां तदानीं श्रुतवादिनं साकृच्य श्रवणमात्रेण वज्रांगो भवदप्यासो जगदं कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्ति मुक्ति प्रदायकः वाराणसी पुरस्न्यायी कोलापुरजपादरः माहुरीपुर भिक्षाक्षी सय्यक्षायी दिगंबरा इंद्रनील समाकारश्चंद्रकांत समद्युतिः वैदूर्य सदृश स्फूर्तिश्च लिंक किंचित जटाधरः स्निग्ध धावल्ययुक्तक्षो अत्यंत नीलकनीनकः भ्रुवक्षः श्मश्रु नीलांकः शशांक सदृशाननः हास निर्जित निहारः कंठ निर्जित कंबुकः मासलासो दीर्घबाहुः पाणि निर्जित पल्लवः विशाल पीन वक्षाश्च ताम्रपाणिर्दलोदरः प्रथुल श्रोणी ललितो विशालज घनस्थः रंभास्तंभोपमानो रूर्जानूर्पूर्वैक जंगकः गुणगुल्फः कूर्मपृष्ठो लसत्पादोपरिस्थलः रक्तारविंद सदृश रमणीय पदाधर चर्मांबरधरो योगी स्मृतगामी शणे शणे ज्ञानोपदेशनिरतो विप्रधरण दीक्षितः सिद्धासन समासीन ऋजोकायो हसन्मुख वामहस्तेन वरदो दक्षिणेन भयाकरः बालोन्मत्त पिशाचिभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगाः सर्वकामदा भस्मोद्धूलित सर्वांगो महापातकनाशनः भुक्तिप्रदो मुक्तिदाता जीवन मुक्तो न संशयः एवं ध्यात्वा अनन्यचितो मदवज्रकवचं पठेत् मामेव पश्यन् सर्वत्र स मया सह सञ्चरेत् दिगम्बरं भस्म सुगन्धलेपनं चक्रं त्रिशूलं डमरूं गदायुधं पद्मासनं योगी मुनीन्द्रवन्दितं दत्तेति नाम स्मरणेन नित्यम् ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पातवान् सूययश्चन्द्रमण्डल मध्यगः कूर्चं मनोमयः पातु हंक्षं द्विदल पद्मभुः ज्योतिरूपो क्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशारब्जस्थतः स्वात्मा अवतांगलं स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृताधिभुः जत्रुणी शत्रुजितः पातु पातु वक्षः स्थलं हरिः काठिदान्त द्वादशार पद्मगौ मारुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोग्यः कुक्षी पातु कृपानिधिः
डकारादि फकारांत दशारस सीरुहे नाभिस्थले वर्तमानो नाभिं वहनात्मको वतुः वह्नि तत्त्वमयो योगी रक्षतान् मणिपूरकं कंठीं कटिस्थ ब्रह्मांड वासुदेवात्मको वतु बकारादि कलारांत षट्पत्राम्बुज बोधकः जलतत्त्वमयो योगी स्वधिष्ठानममावतु सिद्धासन समासीन उरु सिद्धेश्वरो आवतु वादी शांत चतुष्पत्रसरो रोहणी बोधकः मूलाधारं महीरूपो रक्षता दीर्घ निग्रही पृष्ठं च सर्वत्र पातु जानुनस्यत कराम्बुजः जंगे पात्ववधूतेन्द्रः पात्वमङ्घ्रि तीर्थ पावनः सर्वांग पातु सर्वात्मा रोमाण्यवतु केशवः चर्म चर्मांबरः पातु रतं भक्ति प्रियोवतु मासं मासकरः पातु मज्जां मज्जात्मकोवतु अस्थि नरिस्थिदिः पायान मेधान् वेदः प्रपालयेत् शुक्रं सुखकरः पातु चितं पातु दृढा रतिः मनोबुद्धिमहंकारं हृषिकेशात्मकोवतु कर्मेन्द्रियाणि पातवीशः पातु ज्ञानेन्द्रियाणज्यः बन्धून् बन्धुतमः पायाश्च शत्रुभयः पातु शत्रुजित ग्रहाराम धनक्षेत्र पुत्रादीनं शङ्करोवतु भार्यां प्रकृतिवितः पातु पश्वाणीन्द पातु शङ्कर भृत प्राणान् पातु प्रधानाज्ञो भिक्षया दीन पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरी मम प्राच्यां विषहरः पातु पातवाग्नेययां मखात्मकः याम्यां धर्मात्मकः पातु नैऋत्यां सर्ववैहृता वराहः पातु वरुण्यां वायव्यायां प्राणदो अवतु कौबेर्यान् धनदः पातु पातवैश्यानां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ता जटाधरा रक्षहीनमतु यत्यस्थानमं रक्षात्वादिमुनीश्वरः एतन्मे वज्रकवचं यः पठेश्च शृणुयादपि वज्रकायश्चरिञ्जीवी दत्तात्रेयोऽहं ब्रुवम् त्यागी भोगी महायोगी सुख दुःख विवर्जितः सर्वत्र सिद्ध संकल्पो जीवन्मुक्तो वर्तते इक्तयुक्तवान्तर्धदे योगी दत्तात्रेयो दिगंबरा दलादनोऽपि तज्जाप्त्वा जीवन्मुक्तः स वर्तते भिल्लो दूरश्रवाणां तदानीं श्रुतवादिनं साकृच्य श्रवणमात्रेण वज्रांगो भवदप्यासो जगदं कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्र चन्द्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्ति मुक्ति प्रदायकः वाराणसी पुरस्न्यायी कोल्हापुरजपादरः माहुरीपुर भिक्षाक्षी सय्यक्षायी दिगंबरा इंद्रनील समाकारश्चंद्रकांत समद्युतिः वैदूर्य सदृश स्फूर्तिश्च लिंक किंचित जटाधरः स्निग्ध धावल्य युक्तक्षो अत्यंत नीलक नीनकः भ्रुवक्षः श्मश्रु नीलांकः शशांक सदृशाननः हास निर्जित निहारः कंठ निर्जित कंबुकः मासलासो दीर्घबाहुः पाणि निर्जित पल्लवः विशाल पीन वक्षाश्च ताम्रपाणिर्दलोदरः प्रथुल श्रोणी ललितो विशालज घनस्थः रंभास्तंभोपमानो रूर्जानूर्पूर्वैक जंगकः गुणगुल्फः कूर्म पृष्ठो लसत्पादोपरिस्थलः रक्तारविंद सदृश्य रमणीय पदाधर चर्मांबरधरो योगी स्मृतगामी शणे शणे ज्ञानोपदेशनरतो विप्रधरण दीक्षितः सिद्धासन समासीन ऋजो कायो हसन्मुख वाम हस्तेन वरदो
दक्षिणेन भयाकरः बालोन्मत्तपिशाचिभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगाः सर्वकामदा भस्मोद्धूलित सर्वांगो महापातकनाशनः भुक्तिप्रदो मुक्तिदाता जीवन मुक्तो न संशयः एवं ध्यात्वा अनन्यचितो मदवज्रकवचं पठेत् मामेव पश्यन् सर्वत्र स मया सह सञ्चरेत् दिगम्बरं भस्म सुगन्धलेपनं चक्रं त्रिशूलं डमरूं गदायुधं पद्मासनं योगी मुनीन्द्रवन्दितं दत्तेति नाम स्मरणेन नित्यम् ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पातवान् सूययश्चन्द्रमण्डलमध्यगः कूर्चं मनोमयः पातु हंसं द्विदलपद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशारब्जस्थतः स्वात्मा अवताङ्गलं स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृताधिभुः जत्रुणी शत्रुजितः पातु पातु वक्षः स्थलं हरिः काठिदान्त द्वादशार पद्मगौ मारुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोग्यः कुक्षी पातु कृपानिधिः डकारादि फकारान्त दशारस सीरुहे नाभिस्थले वर्तमानो नाभिं वहनात्मको वतुः वह्नि तत्त्वमयो योगी रक्षतान् मणिपूरकं कंठीं कटिस्थ ब्रह्माण्ड वासुदेवात्मको वतु बकारादि कलारान्त षट्पत्राम्बुज बोधकः जलतत्त्वमयो योगी स्वधिष्ठानममावतु सिद्धासन समासीन उरु सिद्धेश्वरो आवतु वादी शांत चतुष्पत्रसरो रोहणी बोधकः मूलाधारं महीरूपो रक्षता दीर्घ निग्रही पृष्ठं च सर्वत्र पातु जानुनस्यत कराम्बुजः जंगे पात्ववधूतेन्द्रः पात्वमङ्घ्रि तीर्थ पावनः सर्वांग पातु सर्वात्मा रोमाण्यवतु केशवः चर्म चर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मासं मासकरः पातु मज्जां मज्जात्मकोऽवतु अस्थिनरिस्थिदिः पायान्मेधान् वेदः प्रपालयेत् शुक्रं सुखकरः पातु चितं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं हृषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पातवीशः पातु ज्ञानेन्द्रियाणज्यः बन्धून् बन्धुतमः पायाश्च शत्रुभयः पातु शत्रुजित ग्रहारामधनक्षेत्र पुत्रादीनं शङ्करोऽवतु भार्यां प्रकृतिवितः पातु पश्वाणीन्द पातु शङ्करभृत प्राणान् पातु प्रधानाज्ञो भिक्षयादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरी मम प्राच्यां विषहरः पातु पातवाग्नेययां मखात्मकः याम्यां धर्मात्मकः पातु नैऋत्यां सर्ववैहृता वराहः पातु वरुण्यां वायव्यायां प्राणदो अवतु कौबेर्यान् धनदः पातु पातवैश्यानां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ता जटाधरा रक्षहीनमतु यत्यस्थानमं रक्षात्वादिमुनीश्वरः एतन्मे वज्रकवचं यः पठेश्च शृणुयादपि वज्रकायश्चरिञ्जीवी दत्तात्रेयोऽहं ब्रुवं त्यागी भोगी महायोगी सुखदुःख विवर्जितः सर्वत्र सिद्धसङ्कल्पो जीवन्मुक्तो वर्तते इक्तयुक्तवान्तर्मुखे
विवर्धते। योगी दत्तात्रेयो दिगंबरा दलादनोऽपि तज्जाप्त्वा जीवन्मुक्तः स वर्तते। भिल्लो दूरश्रवाणां तदानीं श्रुतवादिनं साकृच्य श्रवणमात्रेण वज्रांगो भवदप्यासो। जगदं कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने। कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्ति मुक्ति प्रदायकः। वाराणसी पुरस्न्यायी कोल्हापुरजपादरः माहुरीपुर भिक्षाक्षी सय्यक्षायी दिगंबरा। इंद्रनील समाकारश्चंद्रकांत समद्युतिः वैदूर्य सदृश स्फूर्तिश्च लिंक किंचित जटाधरः। स्निग्ध धावल्ययुक्तक्षो अत्यंत नीलकनीनकः भ्रुवक्षः श्मश्रु नीलांकः शशांक सदृशाननः हास निर्जित निहारः कंठ निर्जित कंबुकः मासलासो दीर्घबाहुः पाणि निर्जित पल्लवः विशाल पीन वक्षाश्च ताम्रपाणिर्लोदरः प्रथुल श्रोणी ललितो विशालज घनस्थः रंभास्तंभोपमानो रूर्जानुर्पूर्वैक जंगकः गुणगुल्फः कूर्मपृष्ठो लसत्पादोपरिस्थलः रक्तारविंद सदृश्य रमणीय पदाधर चर्मांबरधरो योगी स्मृतगामी शणे शणे ज्ञानोपदेशनिरतो विप्रधरण दीक्षितः सिद्धासन समासीन ऋजोकायो हसन्मुख वामहस्तेन वरदो दक्षिणेन भयाकरः बालोन्मत्त पिशाचिभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानंदो निरंजनः सर्वरूपी सर्वदाता सर्वगाः सर्वकामदा भस्मोद्धूलित सर्वांगो महापातक नाशनः भुक्ति प्रदो मुक्तिदाता जीवन मुक्तो न संशयः। एवं ध्यात्वा अनन्यचितो मदवज्र कवचं पठेत् मामेव पश्यन् सर्वत्र स मया सह सञ्चरेत्। दिगंबरं भस्म सुगंध लेपनं चक्रं त्रिशूलं डमरूं गदायुधं पद्मासनं योगी मुनीन्द्र वंदितं दत्तेति नाम स्मरणेन नित्यम्। ओम दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पातवान् सूययश्चन्द्रमण्डल मध्यगः कूर्चं मनोमयः पातु हंक्षं द्विदल पद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशारब्जस्थतः स्वात्मा अवतांगलं स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृताधिभुः जत्रुणी शत्रुजितः पातु पातु वक्षः स्थलं हरिः काठिदान्त द्वादशार पद्मगौ मारुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोग्यः कुक्षी पातु कृपानिधिः डकारादि फकारांत दशारस सीरुहे नाभिस्थले वर्तमानो नाभिं वहनात्मको वतुः वह्नि तत्वमयो योगी रक्षतान् मणिपूरकं कंटिं कटिस्थ ब्रह्मांड वासुदेवात्मको वतु बकारादि कलारांत षट्पत्राम्बुज बोधकः जलतत्वमयो योगी स्वधिष्ठानममावतु सिद्धास
सिद्धासन समासीन उरु सिद्धेश्वरो आवतु वादी शांत चतुष्पत्रसरो रोहणी बोधकः मूलाधारं महीरूपो रक्षता दीर्घ निग्रही पृष्ठं च सर्वत्र पातु जानुनस्यत कराम्बुजः जंगे पात्ववधूतेन्द्रः पात्वमंघ्रि तीर्थ पावनः सर्वांग पातु सर्वात्मा रोमाण्यवतु केशवः चर्म चर्मांबरः पातु रतं भक्ति प्रियोवतु मासं मासकरः पातु मज्जां मज्जात्मकोऽवतु अस्थि नरिस्थिदिः पायान मेधान् वेदः प्रपालयेत् शुक्रं सुखकरः पातु चितं पातु दृढा रतिः मनोबुद्धिमहंकारं हृषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पातवीशः पातु ज्ञानेन्द्रियाणज्यः बन्धून् बन्धुतमः पायाश्च शत्रुभयः पातु शत्रुजित ग्रहाराम धनक्षेत्र पुत्रादीनं शङ्करोऽवतु भार्यां प्रकृतिवितः पातु पश्वाणीन्द पातु शङ्करभृत प्राणान् पातु प्रधानाज्ञो भिक्षया दीन पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरी मम प्राच्यां विषहरः पातु पातवाग्नेययां मखात्मकः याम्यां धर्मात्मकः पातु नैऋत्यां सर्ववैहृता वराहः पातु वरुण्यां वायव्यायां प्राणदो अवतु कौबेर्यान् धनदः पातु पातवैश्यानां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ता जटाधरा रक्षहीनमतु यत्यस्थानमं रक्षात्वादिमुनीश्वरः एतन्मे वज्रकवचं यः पठेश्च शृणुयादपि वज्रकायश्चरिञ्जीवी दत्तात्रेयो हम ब्रुवम् त्यागी भोगी महायोगी सुख दुःख विवर्जितः सर्वत्र सिद्ध संकल्पो जीवन मुक्तो वर्तते इक्तयुक्तवान्तर्धदे योगी दत्तात्रेयो दिगंबरा दलादनोऽपि तज्जाप्त्वा जीवन मुक्तः स वर्तते भिल्लो दूरश्रवानां तदानीं श्रुतवादिनं साकृच्य श्रवणमात्रेण वज्रांगो भवदप्यासो जगदं कुरकंदाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्र चंद्राय परमात्मने कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्ति मुक्ति प्रदायकः वाराणसी पुरस्न्यायी कोल्हापुर जपादरः माहुरीपुर भिक्षाक्षी सय्यक्षायी दिगंबरा इंद्रनील समाकारश्चंद्रकांत समद्युतिः वैदूर्य सदृश स्फूर्तिश्च लिंक किंचित जटाधरः स्निग्ध धावल्य युक्तक्षो अत्यंत नीलक नीनकः भ्रुवक्षः श्मश्रु नीलांकः शशांक सदृशाननः हास निर्जित निहारः कंठ निर्जित कंबुकः मासलासो दीर्घ बाहुः पाणि निर्जित पल्लवः विशाल पीन वक्षाश्च ताम्रपाणिर्लोदरः प्रथुल श्रोणी ललितो विशालज घनस्थः रंभास्तंभोपमानो रूर्जानूर्पूर्वैक जंगकः गुणगुल्फः कूर्म पृष्ठो लसत्पादोपरिस्थलः रक्तारविंद सदृश्य रमणीय पदाधर चर्मांबरधरो योगी स्मृतगामी शणे शणे ज्ञानोपदेशनरतो विप्रधरण दीक्षितः सिद्धासन समासीन ऋजोकायो हसन्मुख वाम हस्तेन वरदो दक्षिणेन भयाकरः बालुन्मत्त पिशाचिभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानंदो निरंजनः सर्वरूपी सर्वदाता सर्वगाः सर्वकामदा भस्मोधूलित सर्वांगो महापातक नाशनः भुक्ति प्रदो मुक्तिदाता जीवन मुक्तो न संशयः एवं ध्यात्वा अनन्यचितो
मदवज्रकवचं पठेत् मामेव पश्यन् सर्वत्र स मया सह सञ्चरेत् दिगम्बरं भस्म सुगन्धलेपनं चक्रं त्रिशूलं डमरूं गदायुधं पद्मासनं योगी मुनीन्द्रवन्दितं दत्तेति नाम स्मरणेन नित्यम् ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पातवान् सूययश्चन्द्रमण्डलमध्यगः कूर्चं मनोमयः पातु हंक्षं द्विदलपद्मभुः ज्योतिरूपो अक्षिणी पातु पातु शब्दात्मकः श्रुति नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशारब्जस्थितः स्वात्मा अवताङ्गलं स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृताधिभुः जत्रुणी शत्रुजितः पातु पातु वक्षः स्थलं हरिः काठिदान्त द्वादशार पद्मगौ मारुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितः स्मृतः हठयोगादियोग्यः कुक्षी पातु कृपानिधिः डकारादि फकारान्त दशारस सीरुहे नाभिस्थले वर्तमानो नाभिं वहनात्मको वतुः वह्नि तत्त्वमयो योगी रक्षतान् मणिपूरकं कण्ठीं कटिस्थ ब्रह्माण्ड वासुदेवात्मको वतु बकारादि कलारान्त षट्पत्राम्बुज बोधकः जलतत्त्वमयो योगी स्वधिष्ठानममावतु सिद्धासन समासीन उरु सिद्धेश्वरो आवतु वादी शांत चतुष्पत्रसरो रोहणी बोधकः मूलाधारं महीरूपो रक्षता दीर्घ निग्रही पृष्ठं च सर्वत्र पातु जानुनस्यत कराम्बुजः जंगे पात्वव भूतेन्द्रः पात्वमङ्घ्रि तीर्थ पावनः सर्वांग पातु सर्वात्मा रोमाण्यवतु केशवः चर्म चर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मासं मासकरः पातु मज्जां मज्जात्मकोऽवतु अस्थिनरिस्थितिः पायान् मेधान् वेदः प्रपालयेत् शुक्रं सुखकरः पातु चितं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं हृषिकेशात्मकोऽवतु कर्मेन्द्रियाणि पातवीशः पातु ज्ञानेन्द्रियाणज्यः बन्धून् बन्धुतमः पायाश्च शत्रुभयः पातु शत्रुजित ग्रहारामधनक्षेत्र पुत्रादीनं शङ्करोऽवतु भार्यां प्रकृतिवितः पातु पश्वाणीन्द पातु शङ्करभृत प्राणान् पातु प्रधानाज्ञो भिक्षया दीन पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरी मम प्राच्यां विषहरः पातु पातवाग्नेययां मखात्मकः याम्यां धर्मात्मकः पातु नैऋत्यां सर्ववैहृता वराहः पातु वरुण्यां वायव्यायां प्राणदो अवतु कौबेर्यान् धनदः पातु पातवैश्यानां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ता जटाधरा रक्षहीनमतु यत्यस्थानमं रक्षात्वादिमुनीश्वरः एतन्मे वज्रकवचं यः पठेश्च शृणुयादपि वज्रकायश्चरञ्जीवी दत्तात्रेयोऽहं ब्रुवं त्यागी भोगी महायोगी सुखदुःख विवर्जितः सर्वत्र सिद्धसंकल्पो जीवन्मुक्तो वर्तते इक्तयुक्तवान्तर्धदे योगी दत्तात्रेयो दिगम्बरः दलादनोऽपि तज्जाप्त्वा जीवन्मुक्तः स वर्तते भिल्लो दूरश्रवाणां तदानीं श्रुतवादिनं साकृच्य श्रवणमात्रेण वज्राङ्गो भवदप्यासो इति श्री दत्तात्रेय वज्रकवचं समाप्तम्।